वैशेषिकाणां मतं खण्डयति अशक्यञ्च कर्तुं सर्वशब्दानां सम्बन्धकरणम् इति। सर्वैः शब्दैः अर्थानां सम्बन्धकरणं नाम सर्वे शब्दाः सन्ति, एकैकस्य शब्दस्य एकैकस्मिन् अर्थे सम्बन्धकरणम्। अयं शब्दः अस्मिन् अर्थे वर्तते, अयं शब्दः अस्मिन् अर्थे वर्तते इति सम्बन्धकरणं तावत् अशक्यं भवति इति उच्यते। यदा न कश्चिदपि शब्दः केनाप्यर्थेन सम्बन्धः आसीत् तदा कथं सम्बन्धः क्रियेत? सम्बन्धकरणं नाम कोऽर्थः? प्रथमतः शब्दः अर्थेन साकम् असम्बद्धः आसीत्, अनन्तरं सम्बन्धः क्रियते इति किल अर्थः। सम्बन्धकरणं नाम पूर्वम् असम्बद्धौ इदानीं सम्बन्धः क्रियते इत्यर्थः। तत्र प्रश्नः क्रियते सम्बन्धं हि कुर्वता अवश्यं केनचित् वाक्येन सह कर्तव्यः। गोशब्दः वर्तते, शासनादिमता गोशब्दः सम्बद्धः, पूर्वम् असम्बद्धः इदानीं सम्बद्धः इति वक्तव्यम्। पूर्वम् असम्बद्धः इदानीं सम्बद्धः इति वक्तव्यं चेत् किं भवति? एकं वाक्यं वक्तव्यं। गौः शासनादिमान्, गौर्नाम शासनादिमान् इति एतादृशरीत्या वक्तव्यं। न च अप्रसिद्धम् अर्थप्रतिपादकत्वेन शासनादिशब्दम् अर्थप्रतिपादनाय शक्नोति कर्त्रा उच्चारयितुं। पश्यतु, शासनादिमान् गौर् इति बोद्धव्यः, शासनादिमान् गौः इति बोद्धव्यः इति अर्थः स्वीक्रियते। गोशब्दस्य अर्थः अनेन न ज्ञायते, शासनादिमान् इत्यस्य अर्थः ज्ञायते वा? तदपि न ज्ञायते, तदपि ज्ञानं तत्र न च अप्रसिद्धं नाम शासनादिशब्दः अर्थप्रतिपादकत्वेन अप्रसिद्धः। अर्थप्रतिपादनाय सः शब्दः कथम् उच्चारयितुं शक्यते? तथा हस्तसंज्ञादयोपि प्रतिपादकत्व असिद्धेः इति। तत्र शासनादिशब्दः अर्थप्रतिपादकत्वेन अप्रसिद्धः तं शब्दं अर्थप्रतिपादनाय कर्ता कथम् उच्चारयितुं शक्नोति? गोशब्दस्य अर्थः न ज्ञातः, शासनादिमान् गौरिति बोद्धव्यः इत्युक्तौ, शासनादिमान् ज्ञातो वा? तेन न ज्ञातः, सः अर्थः अपि न ज्ञातः। आदौ अस्माभिः एवं वक्तव्यं, प्रथमतः शासनादिमान् ज्ञातः, अनन्तरं गोशब्दस्य अर्थो न ज्ञातः, अतः यः अर्थः ज्ञातः, यस्य शब्दस्य अर्थो ज्ञातः, तं शब्दम् उच्चार्य अयं तावत् सम्बन्धं करोति इति अस्माभिः वक्तव्यं। तथा वक्तुं न शक्यते। कुतः इति चेत् तस्यापि शब्दस्य अर्थः न ज्ञातः पूर्वम् आदिकाले। इदानीं तु केचन शब्दाः अर्थवत्वेन ज्ञाताः, केचन न ज्ञाताः इति भवति, प्रथमतः पृच्छ्यते। अनन्तरं यथा हस्तसंज्ञादयोपि तथा हस्तसंज्ञादयोपि प्रतिपादकत्व असिद्धेः। हस्तसंज्ञा वर्तते, हस्तसंज्ञा नाम हस्तेन संज्ञा क्रियते। तत्र एवम् अप्रसिद्धम् अर्थप्रतिपादकत्वेन शासनादिशब्दम् अर्थप्रतिपादकत्वेन अप्रसिद्धं शासनादिशब्दम् अर्थप्रतिपादनाय कर्ता इति न कर्ता उच्चारयितुं न शक्नोति इति अन्वयः। तथा हस्तसंज्ञादयोपि इत्यस्य अर्थः हस्तसंज्ञादिः क्रियते। तत्र हस्तेन संज्ञा क्रियते। हस्तसंज्ञादयोपि प्रतिपादकत्व असिद्धेः। हस्तसंज्ञा क्रियते, हस्तेन एवमस्ति चेत् घटः इति उच्यते इति मन्यते। तत्रापि प्रतिपादकत्वं केन ज्ञातं?
अतः सम्बन्धकरणं तावत् आदौ सर्वेषां शब्दानां सम्बन्धकरणं तावत् आदौ न सम्भवति इति वदति। नन्वेवम् अप्रसिद्धसम्बन्धस्य कथनमपि अनुपपन्नम्। यदि सम्बन्धः अप्रसिद्धः, यस्य शब्दस्य अर्थेन साकं सम्बन्धः अनुपपन्नः, यस्य शब्दस्य अर्थेन साकं सम्बन्धः अनुपपन्नः, तस्य शब्दस्य कथनमपि अनुपपन्नं। सः शब्दः कथं कथयितुं शक्यते? कथम् इति चेत् यद्यपि तदा वक्तुः प्रसिद्धसम्बन्धत्वात् सम्बन्धकथनाय वाक्योच्चारणं सम्भवति, तथापि श्रोतारः अप्रसिद्धसमस्तपदार्थाः बालाः कथं वाक्येन सम्बन्धं प्रतिपद्येरन् तत्र वदति नन्वेवम् इति अस्ति। नन्वेवम् इति मध्ये शङ्का। अप्रसिद्धसम्बन्धस्य तत्र सम्बन्धः अप्रसिद्धश्चेत् कथं वाक्यकथनं सङ्गच्छति इति प्रश्नः पूर्वपक्षिणं प्रति सिद्धान्तिना पृष्टम्। इति प्रश्नः पूर्वपक्षिणं प्रति सिद्धान्तेन कृतः। वाक्यं कथं प्रयोक्तुं शक्यते? सम्बन्धं हि कुर्वता अवश्यं केनचित् वाक्येन सः कर्तव्यः, सः नाम सम्बन्धः कर्तव्यः इति पूर्वमुक्तम्। अयं दोषः मम पक्षे भवता उच्यते, भवतां पक्षेपि अयं दोषः भवति इति वदति। कथम् इति चेत् नन्वेवम् अप्रसिद्धसम्बन्धस्य कथनमपि अनुपपन्नम्। अप्रसिद्धसम्बन्धस्य शब्दस्य कथनं भवतां पक्षे कथं सङ्गच्छते? भवता किम् उक्तं? सम्बन्धः न क्रियते इत्युक्तं। सम्बन्धः क्रियते इति तार्किकेण उक्तं। तस्य पक्षस्य खण्डनं प्रवर्तते। तार्किकः पृच्छति भवतां पक्षे सम्बन्धः न क्रियते किल? वदामि नित्यः इत्येव स्वीक्रियते, सम्बन्धः न क्रियते, समीचीनं, सम्बन्धः न क्रियते नित्यः। परन्तु न ज्ञातश्चेत्, नित्यश्चेत् ज्ञातव्यम् इति तु नास्ति किल? नित्यश्चेत् ज्ञातव्यः इति तु नास्ति निर्बन्धः। अप्रसिद्धसम्बन्धस्य शब्दस्य कथनं कथं सम्भवति भवतां पक्षे? तदेव उपादयति। तत्र वक्तुः सम्बन्धः प्रसिद्धः ज्ञातः, वक्तुः सम्बन्धः तदानीं ज्ञातः। अतः सः वाक्य सम्बन्धकथनाय सम्बन्धः अस्ति, नित्यः सम्बन्धः अस्ति इति कथनाय सः वाक्योच्चारणं कर्तुं शक्नोति। तथापि श्रोतारः अप्रसिद्धसमस्तपदार्थाः, श्रोतारः श्रोतॄणां पदार्थ ज्ञानं नास्ति। तेषां सविधे वाक्यप्रयोगेण कथं सम्बन्धज्ञानं सम्पादयितुं शक्यते? तेषां सविधे वाक्यप्रयोगेण कथं सम्बन्धः ज्ञापयितुं शक्यते? तस्मात् करणवत् कथनमपि अनुपपन्नं। तत्र सम्बन्धकरणं यथा अनुपन्नं तथा सम्बन्धकथनमपि अनुपन्नं। भवान् नित्यसम्बन्धः इति वदति, सम्बन्धः कथ्यते, सम्बन्धः केनचित् वाक्येन कथनीयः। तत्र पश्यन्तु, इदानीं वयमपि शृणुमः, कश्चन उपन्यासं करोति, तत्र कस्यापि शब्दस्य अर्थः न ज्ञायते चेत् किं कुर्मः? कस्यापि शब्दस्य अर्थः यदि न ज्ञायते तर्हि सा कश्चन उपदिशति, न्यूट्रान् प्रोटान् किमपि अस्ति किल, तद्विषये वदति। न्यूट्रान् इत्यस्य अर्थः अनेन न ज्ञायते, अयं शृणोति, ओहो न्यूट्रान् ज्ञातुम् अहम् आगतः इति। तत्र सः बहून् शब्दान् प्रयुङ्क्ते, एकोपि शब्दः न ज्ञातश्चेत् न्यूट्रान् कथं ज्ञायते? उपवेशनस्य प्रयोजनं किमपि नास्ति किल? तदेव च सम्बन्धकरणं यथा न सम्भवति तथा सम्बन्धकथनमपि अनुपपन्नं। नैष दोषः कथयितुस्तावत् न कर्तुरिव अशक्तिः। वदति यः कथयति तस्य अशक्तिर्नास्ति, यः कर्ता भवति सम्बन्धं करोति तस्य अशक्तिः उक्ता। कथयितुः अशक्तिर्नास्ति, उपायः भवति। प्रतिपत्तारस्तु उपायाभावात् न प्रतिपद्यन्ते इति दृष्टविरुद्धं। सम्यक् वदति। पश्यतु, कर्ता नाम सम्बन्धकर्ता,
संबंधं यः करोति तस्य आसक्तिर्भवति सर्वान् सम्बन्धान् अयं कथं कर्तुं शक्नोति इति प्रश्नः कृतः परन्तु अस्य तु कथयितुः आसक्तिर्नास्ति विद्यमानं सम्बन्धं सः कथयति विद्यमानं सम्बन्धं सः कथयति कथयितुम् उपायः वर्तते परन्तु प्रतिपत्तारः श्रोतारः सन्ति किल तेषाम् उपायः नास्ति अतः ते न प्रतिपद्यन्ते इति किल भवता उक्तं तत् दृष्टविरुद्धं प्रतिपद्यन्ते तेऽपि जानन्ति श्रोतारः अपि अवगच्छन्ति इति दृश्यन्ते हि अप्रसिद्ध समस्त शब्दार्थाः बालाः वृद्धेभ्यः सम्बन्धं प्रतिपद्यमानाः तत्र एकस्यापि शब्दस्य अर्थः न ज्ञातः बालेन सः बालः वृद्धेभ्यः सम्बन्धं जानाति इदं तु लोके वर्तते किल सम्बन्धः कथयितुं न शक्यते इति भवान् कथं वदति न हि दृष्टे अनुपपन्नं नाम इति इतः परं प्रश्नः भवति कथम् अवगच्छन्ति सः सम्बन्धो नित्यः तव मते सम्बन्धं तु सः कथयति सम्बन्धं यः कथयति सः जानाति सम्बन्धं सः जानाति श्रोता सम्बन्धं तु अवगच्छति अरे कथम् अवगच्छेत् तस्य वाक्यघटक शब्दानाम् अर्थाः न ज्ञायन्ते चेत् वाक्यप्रतिपादनेनापि सम्बन्धज्ञानं कथं भवितुमर्हति गोशब्देन गौर्बोद्धव्यः इति वाक्यं प्रयुङ्क्ते सास्नादिमान् बोद्धव्यः इति वाक्यं प्रयुङ्क्ते अयं तु गोशब्दस्य अर्थं न जानाति शास्त्रादिमत् शब्दस्य अर्थं न जानाति बोद्धव्यः इति शब्दस्य अर्थं न जानाति तर्हि कथम् अयं सम्बन्धं जानीयात् एवं किल प्रश्नः उपाय संभव न हि दृष्टे अनुपपन्नं नाम पश्यतु सर्वे अवगच्छन्ति किल कथम् अवगच्छन्ति किञ्च अस्ति उपायः बालानाम् उपायः अस्ति न अवश्यं सम्बन्धकथनवाक्येनैव वृद्धेभ्यः बालाः सम्बन्धं प्रतिपद्यन्ते वाक्येनैव सम्बन्धः ज्ञातव्यः इति निर्बन्धो नास्ति सम्बन्धकथनवाक्येनैव वृद्धेभ्यः बालाः सम्बन्धं प्रतिपद्यन्ते इति तु नास्ति इति निर्बन्धो नास्ति तथा निर्बन्धः अस्ति चेत् अस्य वाक्यस्य ये शब्दाः तेषाम् अर्थाः कथं ज्ञाताः इति प्रश्नः भवति किन्तु यदा वृद्धाः प्रसिद्धसम्बन्धाः स्वकार्यार्थेन व्यवहरन्ति वृद्धानां सम्बन्धज्ञानम् अस्ति ते तावत् स्वकार्यार्थेन व्यवहरन्ति घटम् आनय घटं नय घटं स्थापय पटम् आच्छादय इत्यपि वदन्ति स्वकार्यार्थं व्यवहरन्ति तेषां तु सम्बन्धज्ञानम् अस्ति तदा तेषाम् उपशृण्वन्तो बालाः सम्बन्धं प्रतिपद्यन्ते एतस्य वाक्यस्य ये शब्दाः सन्ति तेषां शब्दानाम् अर्थज्ञानम् अस्ति इति न निर्बन्धः व्यवहारं दृष्ट्वा अस्य शब्दार्थज्ञानं भवति व्यवहारात् शक्तिग्राहः इत्युच्यते किल व्यवहारात् शक्तिग्राहः इति तदेव वदति उपदेशः कर्तव्यः इति न निर्बन्धः उपदेशः कर्तव्यः इति न निर्बन्धः तत्र बालं तत्र पुरतः उपस्थाप्य अरे गौः नाम सास्नादिमान् घटो नाम कम्बुग्रीवादिमान् इति उपदिशति इति न अत एव तत्र बालकाः शिशवः भवन्ति संस्कृतम् अध्यापनीयम् इति चेत् किं कुर्वन्ति तत्र शिशुम् आहूय तत्र एवं जानुं प्रदर्श्य अयं जानुः इति तत् स्पृष्ट्वा वदन्ति अयं जानुः अयं हस्तः इदं शिरः इति स्पृष्ट्वा प्रदर्शयन्ति चेत् सः जानाति व्यवहारेण जानाति बालः किञ्च अस्ति उपायः बालानाम् इति उक्तमस्ति यदा हि केनचित् गामानयेत्युक्तः कश्चित् शास्त्रादिमन्तम् आनयति तदा समीपस्थो बालः अवगच्छति यस्माद् अयम् एतद्वाक्य श्रवणानन्तरम् अस्मिन्नर्थे प्रवर्तते तस्मात् अस्माद् वाक्याद् अयमर्थः प्रत्यायितः
एतदपेक्षया सुलभतया कथं लिखितुं शक्यते यस्मात् अयम् एतद्वाक्यश्रवणानन्तरम् एतस्मिन् अर्थे प्रवर्तते गोरूप अर्थे प्रवर्तते तस्मात् अस्माद् वाक्यात् अयमर्थः ज्ञापितः इत्येवं सम्मुग्धरूपेण अवगतं प्रत्यायकत्वम् इदं वाक्यं गां बोधयति इति सम्मुग्धरूपेण जानाति गां बोधितो गवानयनं बोधितो गवानयनं बोधयति सम्मुग्धरूपेण गामानय इति वाक्यं गवानयनं बोधयति तत्र सम्मुग्धरूपेण गां बोधयति इत्यपि वक्तुं शक्यते चिन्ता नास्ति गवानयनं तु बोधयति तत्र कः शब्दः कं बोधयति इति अनन्तरं जानाति पश्चात् बहुषु प्रयोगेषु अन्वयव्यतिरेकाभ्यां बहवः प्रयोगाः गाम् आनय गां वधान अश्वम् आनय इति बहुषु प्रयोगेषु अन्वयव्यतिरेकाभ्यां नाम आवाप उद्वापाभ्याम् इति लिखन्ति किल किञ्चित् पदम् अनुवर्तते किञ्चित् पदं नानुवर्तते वाक्यभागानां पदानां पदभागानां च न केवलं तत्र गाम् इत्यस्य अयमर्थः बधान इत्यस्य अयमर्थः इति प्रथमतः जानाति अनन्तरं प्रकृतिप्रत्यय विषयेपि जानाति प्रकृतिप्रत्यय विषयेपि आवाप उद्वापो भवतः पदानां पदभागानां च प्रकृतिप्रत्ययानां वाक्यार्थभागेषु पदार्थेषु विविच्यते वाक्यार्थस्य यो भागः पदार्थः वाक्यार्थस्य भागाः पदार्थः तत्रापि विवेकः भवति तस्मात् न पौरुषेयः सम्बन्धः इति न तद्वशेन पुरुषापेक्षा अस्ति इति सिद्धम् अनपेक्षं वेदानां प्रामाण्यम् सम्बन्धाक्षय परिहारः इति नामस्य तत्र सम्बन्धार्थं पुरुषापेक्षा नास्ति सम्बन्धकरणार्थं पुरुषापेक्षा नास्ति इति तार्किकमतं खण्डयति इतः परं चित्राविषये यच्च अनन्तरफल अनुपलब्ध्या चित्रादीनां न पश्वादिफलत्वं स्यादेवं तत्र अनन्तरफल अनुपलब्ध्या तत्र चित्रया यजेत पशुकामः इति वाक्यमस्ति कश्चन चित्रायागम् अनुष्ठितवान् अनन्तरं पश्यति पश्वादिफलं न दृश्यते अनन्तरफल अनुपलब्ध्या चित्रादीनां न पश्वादिफलत्वम् इति स्याद् एवं यदि प्रत्यक्षादि पंचकमेव प्रमाणं स्यात् तदा हि अनन्तरफल उपलम्भादेव तत्साधनत्वं स्यात् नान्यथा तत्र प्रत्यक्षादीनि पंच प्रमाणानि प्रत्यक्षम् अनुमानम् उपमानम् अर्थापत्तिः अनुपलब्धिः इत्येव यदि प्रमाणानि भवेयुः तदा भवदुक्तं स्वीक्रियते चित्रायागः कृतः अव्यहितोत्तरं फलं न लब्धं तर्हि चित्रायागस्य वैयर्थ्यम् इति शब्दस्यापि प्रमाणत्वम् अस्ति किल शब्दस्यापि प्रमितिजनकतया प्रत्यक्षादिवत् प्रमाणत्वात् तेन च चित्रादीनां पशुसाधनत्वावगमात् असत्यपि अनन्तर उपलम्भे सिद्ध्यति तत्साधनत्वम् तत्र चित्रादीनां पशुसाधनत्व अवगमात् चित्रादीनां पशुसाधनत्वं अवगम्यते असत्यपि अनन्तर उपलम्भे अनन्तर उपलम्भः असन् चेदपि तत्साधनत्वं सम्भवति इति ननु प्रमाणान्तर विरोधात् अप्रामाण्यम् इत्युक्तम् इदानीं कश्चन पूर्वपक्षः अनूद्य खण्ड्यते कः पूर्वपक्षः इति चेत् प्रमाणान्तर विरोधः वर्तते चित्रायागः क्रियते झटिति फलं नागतं तत्र झटिति फलं नागतं योग्यानुपलब्धिः वर्तते चित्रायाग अनुष्ठान अनन्तरं फलं न दृश्यते प्रमाणान्तर विरोधः प्रमाणान्तर विरोधात् अप्रामाण्यम् इत्युक्तम् प्रमाणान्तर विरोधात् अप्रामाण्यम् इति उक्तं न तदभावात् प्रमाणान्तरं किम् अनुपलब्धि बाधितम् इदं फलसाधनत्वम् अनुपलब्धि बाधितम् इति तदभावात् नहि तत्र शब्दः चित्रया यजेत पशुकामः इति शब्दः अयं शब्दः चित्रायाग करण अनन्तरमेव फलं भवति इति बोधयति वा चित्रायागेन फलं भवति इत्येव बोधयति
चित्रायाग समनन्तरमेव फलं भवति इति बोधयति वा? तथा न बोधयति। तर्हि को विरोधः? साधनत्वमेव प्रतिपन्नं तन्मात्र वचनात्। साधनत्वमेव प्रतिपन्नं, साधनत्वमेव प्रतिपन्नं, अव्यवहित साधनत्वं तु न प्रतिपन्नं। तस्य च अपूर्वद्वारेण कालान्तरेऽपि सम्भवति। तत्र तैलपानादिवत् साधनत्वोपपत्तेः। तैलपानं क्रियते, बाल्यादारभ्य तैलपानं कश्चन करोति प्रतिदिनं, तस्य पुष्टिः भवति। तैलपानं क्रियते, झटिति पुष्टिः भवति वा? तथा नास्ति, क्रमेण भवति। तद्वत् यत्तु प्रागनुष्ठानात् शास्त्रार्थ अवधारण वेलायां न अपूर्वम् अन्तर्भावितम् इत्युक्तम्। तत्र पश्यतु, चित्रया यजेत पशुकामः इति वाक्यं शृणोति, अनन्तरम् अनुष्ठानं करोति, अनुष्ठानं करोति, अनुष्ठानानन्तरं पश्यति पशवः केऽपि द्वारे न तिष्ठन्ति। अनन्तरं किं चिन्तयति? ओहो, चित्रया यजेत पशुकामः इत्यत्र चित्रायागस्य पशुसाधनत्वम् उक्तं, तत् सद्वारकम् इति निश्चिनोति। परन्तु शास्त्रार्थ अवधारण वेलायां तथा न निश्चिनोति। शास्त्रार्थ अवधारण वेलायां तथा न निश्चिनोति। अवगतं वा? यत्तु प्राग अनुष्ठानात् शास्त्रार्थ अवधारण वेलायां न अपूर्वम् अन्तर्भावितम् इत्युक्तम्। अपूर्वस्य अन्तर्भावः तत्र नास्ति। अपूर्वस्य अन्तर्भावः कदा? शास्त्रार्थ अवधारण वेलायां नास्ति, अनुष्ठानानन्तरमेव भवति। तत् यद्यप्येवं तथापि पश्चादेवम् अवगच्छति। सत्यं चित्रया यजेत पशुकामः इति वाक्यमस्ति। चित्रायागः पशुफलसाधनम् इति शास्त्रार्थः अवगम्यते। तत्र अपूर्वस्य प्रसक्तिर्नास्ति, अपूर्वस्य प्रसक्तिः नास्ति। तर्हि साधनत्वं बाधितं किल? अपूर्व अघटितं साधनत्वं तु बाधितमेव किल इति प्रष्टुः आशयः। तत्र वदति सत्यं, प्रथमतः अपूर्वघटितं साधनत्वं नावगम्यते। साधनत्वमात्रेऽपि शब्देन उक्ते भ्रान्त्या मया साक्षात् साधनत्वमेव प्रतिपन्नं, तच्च इदानीम् अन्यथा जातं। साधनत्वमात्रं प्रतिपन्नं, शब्देन उक्तं। सः चिन्तयति, अनुष्ठानं करोति, पशवः न दृष्टाः, मया भ्रान्त्या साक्षात् साधनत्वं प्रतिपन्नं, इदानीम् अन्यथा जातम्, अतः इदं तु परम्परया साधनत्वमेव वक्तव्यमत्र। नूनम् अस्य केनापि द्वारेण कालान्तरे फलम्, एवं किल? प्रागपि च शक्यम् एव अपूर्वम् अवगन्तुम्। प्रथमतः एवम् उक्तमस्ति, सत्यं शास्त्रार्थ अवधारण वेलायाम् अपूर्वं नागतं, तत् स्वीकृतम्। शास्त्रार्थ अवधारण वेलायाम् अपूर्वं नागतम्, अपूर्वं न इति उक्तं किल? तत् स्वीक्रियते। परन्तु शास्त्रार्थ अवधारण वेलायाम् अपूर्वं तु न ज्ञातं। शास्त्रार्थ अवधारण वेला नाम का? यदा तावत् चित्रया यजेत पशुकामः इति वाक्यं श्रूयते, अर्थज्ञानं भवति, तदा अनुष्ठानानन्तरमेव शास्त्रार्थ निष्कर्षः क्रियते। अपूर्वद्वारा साधनत्वम् इति एकं समाधानम् उक्तं। द्वितीयं समाधानम्, अनुष्ठानात् प्रागपि अपूर्वं ज्ञातुं शक्यते। कथम् इति चेत्, अनेकेषाम् अङ्गप्रधानकर्मणां क्षणिकाणाम् अपूर्वमन्तरेण योगपद्य असम्भवात् पश्वादीनां च दृष्टकारणापेक्षत्वात् न क्षणमात्रेण उत्पत्तिः संभवति इति अवश्यं भावि अपूर्वम्। एवं भवति। चित्रया यजेत पशुकामः इति वाक्यं शृणोति, फलं पशुः, इदं फलं चित्रायागेण भवति इति तेन ज्ञातव्यं। तदानीमेव सः चिन्तयति, अंगानि बहूनि भवन्ति, प्रधानकर्माणि बहूनि भवन्ति। चित्रायागो नाम बहूनां कर्मणां समूहः। दधि मधु घृतम् आपोधानाः इति चित्रा इति एकवचनमस्ति। तत्र अंगयागाः, अंगकर्माणि बहूनि, प्रधानकर्माणि बहूनि, तानि सर्वाणि अपि क्षणिकानि। एतानि सर्वाणि मिलित्वा
एतानि सर्वाणि अंगप्रधानकर्माणि मिलित्वा फलं साधयन्ति। कथं मेलनं भवति, योगपद्यं भवति, कथं योगपद्यं भवति इति प्रश्नः। कथं योगपद्यं भवति? अपि च एतेषां योगपद्यं न भवति। पश्वादि फलमस्ति किल, तस्य दृष्टकारणापेक्षा वर्तते। पशुः भवति इत्युक्तौ चित्रे यजेत पशुकामः इत्यत्र अपूर्वद्वारेणापि पशुफलं भवति इत्यस्य कोऽर्थः ज्ञायते। पशु आविर्भवति इति नार्थः। पशु आविर्भवति वा तस्य पुरतः? तथा किमपि नास्ति, तथा किमपि नास्ति। तत्र पश्वादीनाञ्च दृष्टकारण अपेक्षत्वात्। दृष्टकारण पशूनां तत्र लाभः चेत् दृष्टकारणम् अपेक्षितमस्ति किल। कश्चन जनः पशुं ग्रामान्तरात् आनीय ददाति, बहु कार्यमस्ति किल, न क्षणमात्रेण उत्पत्तिः सम्भवति इति अपूर्वं किञ्चित् अवश्यं स्वीकर्तव्यमेव। अपूर्वं किञ्चित्, यथा कुलालः मृत्पिण्डे घटं निर्माति, अनन्तरक्षणे घटो जायते, तद्वत् अत्र नास्ति। न च पश्वाद्युत्पत्तिमात्रं फलम्, उपभोगस्य तु चिरकालत्वात्। यावद् उपभोगम् अवस्थास्यमानेन केनचित् भवितव्यं, तत्र पशुकामः इत्यस्य विवरणम् अत्रैव करोति। चित्रया यजेत पशुकामः नाम पशुः लब्धः। चित्रया यजेत पशुकामः न पशुः लब्धः इत्येव अर्थः न। पशुः अस्माकं पुरतः आगतः, फलम् आगतम् इति न। चिरकालम् उपभोगः कर्तव्यः किल। पशुः अस्य फलम् इत्युक्तौ कोऽर्थः? तं पशुं बद्ध्वा अयं बहुकालं यावत् क्षीरं पिबति। उपभोगस्य तु चिरकालत्वात्। यावद् उपभोगं चित्रायागः भवति वा? यागः क्रियते, अनन्तरक्षणे पशुः लब्धः इति मन्यतां, तथा नास्ति मन्यतां। तथापि क्लेशः भवत्येव। यावत्पर्यन्तम् अयं पशुम् उपभुङ्क्ते तावत्पर्यन्तं चित्रायागः भवति वा? अतः अपूर्वं तावत् किञ्चित् स्थायी स्वीकर्तव्यमेव। न च क्रियायाः तावत्कालम् अवस्थानं सम्भवति इति अपूर्वम् अङ्गीकर्तव्यम् इति। तद्वारेण युक्तं कर्म कालान्तरे फलदम् इति न अनन्तर अनुपलब्ध्या शास्त्रस्य बाधः। स्पष्टमस्ति। अनन्तरम् अनुपलब्ध्या, अनन्तरं फल अनुपलब्ध्या शास्त्रस्य बाधः न कर्तव्यः। चित्राक्षय परिहारः जातः। इतः परम् आत्मवादः, अयम् आत्मवादः महान् अस्ति। यत्तु प्रत्यक्ष विरुद्धं वचनम् उपन्यस्तं, प्रत्यक्ष विरुद्धं वचनम् उपन्यस्तम् इति प्रश्नः कृतः। स एष यज्ञायुधी यजमानः अंजसा स्वर्गं लोकं याति। यज्ञायुधी यजमानः, यज्ञायुधानि इति दश, एतानि दश यज्ञायुधानि इत्यस्ति। दश यज्ञायुधानि भवन्ति। यज्ञायुध विशिष्टः यजमानः अंजसा स्वर्गं लोकं याति। आञ्जस्येन स्वर्गं लोकं याति। सः आयुधानि स्वीकृत्य स्वर्गं प्रति गच्छति इति। नाम शरीरं यज्ञायुध संयुक्तं, शरीरं यज्ञायुध संयुक्तम् उच्यते। यज्ञायुध संयुक्तं शरीरं गच्छति वा? तत्र दिष्टाग्निहोत्रे शरीरे यज्ञायुधानि स्थाप्यन्ते। तावता तैः यज्ञायुधैः साकं अयं यजमानः गच्छति वा? तद अभिधीयते अर्थवादत्वात् अस्य अन्यपरत्वात् न स्वार्थे प्रमाणान्तर विरोधो दोषः। अयम् अर्थवादः। अन्यपरः स्वार्थे प्रमाणान्तर विरोधः भवति चेत् भवतु। तद्रजतगुं हिरण्यम् अभवत् इत्यस्ति। अश्रु यदश्रु अशीयत, तद् अश्रु हिरण्यम् अभवत् इत्युक्तौ विरुद्धमस्ति, प्रत्यक्ष विरुद्धमस्ति। यदि अश्रु रजतं भवति इत्युक्तौ यदा यदा रजतम् अपेक्षितं तदानीं किञ्चित् अश्रुपातः क्रियते चेत् रजतं लभ्यते। रजतं तु न लभ्यते। यदि रजतम् अपेक्षितं, तत्र गृहे बालकः अस्ति, तं एकवारं ताडयित्वा रजतं प्राप्नोति वा? प्रत्यक्ष विरुद्धमिदं।
प्रमाणांतर विरोधः अस्ति चेदपि न दोषः यथा अन्यपरः तत्र यागे रजतदान निंदार्थम इदं वाक्यम् उक्तं तावदेव यागे रजतदान निंदार्थम इदं प्रोक्तं तद्वत् यज्ञायुधि यजमानः इति वाक्यमपि तत्र अन्यपरं वाक्यं भो अत्र अत्र एका शङ्का वर्तते किमर्थं निन्दनीयं यदि तथा नास्ति अश्रुजं नास्ति तर्हि किमर्थं निन्दनीयं निन्दा किमर्थं कर्तव्या नहीं अश्रुजम् इति कृत्वा निन्दा क्रियते तर्हि अश्रुजम् इत्यस्य विश्वासो यदि न भवति तर्हि निन्दा मात्रं किमर्थम् अङ्गीकर्तव्यं नहीं तथा नास्ति रजतं नदेयम् इति तु निषेधः रजतं किमर्थं निषेधः किमर्थं वदामि रजतं नदेयम् इति निषेधः क्रियते निषेधः केवलं क्रियते चेत् जनः न विश्वसति किमपि वक्तव्यं तत्र इदं तु अश्रुणः पुरास्य संवत्सरात् गृहे रुदन्ति अश्रुजं हि तत् इदं तु अश्रुजम् अस्ति यदि रजतदानं क्रियते तदा अस्य गृहे पुरास्य संवत्सरात् जनाः रुदन्ति इत्युक्तौ ओहो इदं तु रजतदानं न कर्तव्यं रजतदानं न कर्तव्यम् इति किञ्चित् मनसि धारणार्थं तथा वदति वेदः तावदेव तत्र तु स्वार्थे प्रामाण्यं वक्तव्यम् इति निर्बन्धः नास्ति यथा लोके तत्र तैलपानार्थं माता शिखा ते वर्धते वत्स इति तव शिखा वृद्धिः भवति इदं तैलपानं स्वीकुरु इति वदति वस्तुतः शिखायाः वृद्धिः कापि न भवति तैलपानं तेन कर्तव्यं बालकेन सा न करोति तदर्थं कि उपच्छन्दनवाक्यं किञ्चित् वक्तव्यं भवति लोके दृश्यते किल तद्वत् वेदः वदति इति अभिप्रायः न च विरोधोऽपि विद्यते पूर्वं किमुक्तं विरोधः वर्तते इत्युक्तं स एष यज्ञायुधि यजमानः इत्यत्र विरोधः वर्तते इत्युक्तं यज्ञायुध विशिष्टः सन् अयं स्वर्गलोकं प्रति गच्छति वा इदानीं विरोधः अपि नास्ति इति वदति कथं न हि अनेन शरीरस्य स्वर्गगमनम् उच्यते शरीरस्य स्वर्गगमनम् उच्यते चेत् विरोधः भवति किं तर्हि आत्मनः यस्य एतत् शरीरं सोऽपि हि शरीरेणोरभेदोपचारेण तत्र यस्य आत्मनः एतत् शरीरं शरीरिणोः अभेदोपचारः क्रियते तर्हि किं भवति यज्ञायुधी आत्मा वस्तुतः यज्ञायुध विशिष्टं भवति शरीरं यज्ञायुधानि शरीरे स्थाप्यन्ते आत्मनि न स्थाप्यन्ते शरीरिणोः अभेदोपचारेण शरीरस्थेन यज्ञायुधित्वेन शरीरे यद् यज्ञायुधित्वं वर्तते इदं शरीरस्थेन यज्ञायुधित्वेन प्रत्यक्षत्वेन व्यपदिश्यते पश्यतु शरीर आत्मनोः अभेद उपचारः स एष यज्ञायुधि यजमानः अंजसा स्वर्गं लोकं याति इत्युक्तौ वस्तुतः आत्मा याति यज्ञायुधित्वं कुत्र अस्ति शरीरे अस्ति तयोर अभेदोपचारेण प्रत्यक्षत्वेन व्यपदिश्यते पश्यतु स एष यज्ञायुधि यजमानः इत्युक्तौ एषः सः एषः इत्युक्तौ प्रत्यक्षत्वेन व्यपदेशः भवति एवं किल प्रत्यक्षत्वेन व्यपदेशो भवति वा न वा स एष यज्ञ सः सोऽयं देवदत्तः ग्रामं प्रति आगतवान् इत्युक्तौ कोऽर्थः प्रत्यक्षः इति किल अर्थः तदेव वदति अत्र कुत्र अस्ति आत्मनो वा स्वर्गगमनं शरीरे उपचर्यते आत्मनः स्वर्गगमनम् अस्ति तत् शरीरे उपचर्यते शरीरे वर्तमानं प्रत्यक्षं यज्ञायुधित्वम् आत्मनि उपचर्यते शरीरे वर्तमानं यज्ञायुधित्वं यत् प्रत्यक्षं तत् आत्मनि उपचर्यते आत्मनः यत् स्वर्गगमनं तत् शरीरे उपचर्यते यजमान शब्दोऽपि यागस्वामित्वात् कर्तृत्वाच्च वाचकः यागस्वामिकः यागजन्य फलभाक् यागस्वामी यागकर्ता च स एव
अतः तस्यैव वाचकः आत्मनो वाचकः न च शक्यते तस्य कापिलवत् अकर्तृत्वं वक्तुं। कापिलमते सांख्यमते अकर्तृत्वम् उक्तं तत् अस्माभिर्नोच्यते। वयम् आत्मनः अकर्तृत्वं तत्र अकर्तृभावः इति वाक्यमस्ति इति मन्ये। पुरुषोऽस्ति भोक्तृभावात् इति उच्यते किल। तत्र आत्मनः कर्तृत्वं नास्ति इति सांख्याः वदेयुः, वयं न वदामः। श्रुतिविरोधात्। श्रुतौ आत्मनः कर्तृत्वम् उक्तं। सर्वत्र हि कर्तृभोक्तृशब्दयोः सामानाधिकरण्यं दृश्यते। यः कर्ता सः भोक्ता। शास्त्रदृष्टं फलं कर्तरि वा प्रयोक्तरि। शास्त्रदृष्टं फलं प्रयोक्तरि इति उच्यते। यजमानः स्वर्गं लोकं याति इति अत्रापि वर्तते। यजमानः स्वर्गं लोकं याति, यजमानः यागकर्ता स्वर्गं लोकं याति इति अत्रापि उक्तमस्ति। तथा च य एवं विद्वान् अग्निं चिनुते रुद्रोत्येव। यः एवं विद्वान् अग्निं चिनुते, एवं ज्ञानपूर्वकं यः अग्निचयनं करोति सः रुद्रोति। रुद्रोति नाम वर्धते इत्यर्थः। रुद्धिः तस्य भवति। य एवं विद्वान् अतिरात्रेण यजते स्वर्गमेव लोकमेति। तथा उपनिषत्स्वपि संकल्पादेवास्य पितरः समुत्तिष्ठन्ति इति कर्तृत्व अभिधायिन्या षष्ठ्या आत्मनः संकल्पं प्रति कर्तृत्वम् उक्तम्। संकल्पादेवास्य पितरः समुत्तिष्ठन्ति। अस्य इति षष्ठी वर्तते। अस्य संकल्पात् एतत् कर्तृकः संकल्पः इत्यर्थः। संकल्पादेवास्य पितरः समुत्तिष्ठन्ति इति कर्तृत्व अभिधायिन्या षष्ठ्या आत्मनः संकल्पं प्रति कर्तृत्वम् उक्तम् अस्ति। अवगतं वा? संभवति च सर्वगतस्यापि आत्मनः। तत्र मुक्तिप्रकरणे इदमस्ति। संकल्पादेवास्य पितरः समुत्तिष्ठन्ति। अयं मुक्तः यथा संकल्पं करोति तदानीमेव सर्वं जायते। तेन किमपि कार्यं कर्तव्यम् इति नास्ति। इच्छाबलादेव भवति इत्यर्थः। संभवति च आत्मा तु सर्वगतः विभुः। मीमांसकमते विभुः आत्मा। तस्य आत्मनः याग ज्ञान प्रयत्न संकल्पादिषु साक्षादेव कर्तृत्वम्। आत्मा विभुः। तस्य यागे ज्ञाने प्रयत्ने संकल्पे अन्यत्र च साक्षादेव कर्तृत्वं भवितुमर्हति किल। अत्र ऋत्विग्द्वारा कर्तृत्वं तु अन्यत्र। यागादिषु साक्षादेव कर्तृत्वं। ऋत्विजः क्रयक्रीताः ते तावत् दक्षिणार्थम् आनीताः। दक्षिणाग्रहणानन्तरं ते गच्छन्ति। न हि वयं स्पन्दमेव क्रियाम् उपगच्छामः वैशेषिकवत्। येन आत्मनः कर्तृत्वं न स्यात्। तत्र स्पन्दः क्रिया इति वैशेषिकाः स्वीकुर्वन्ति। वयं स्पन्द एव क्रिया इति न स्वीकुर्मः। अन्यादृशक्रियापि अस्माकम् अस्ति। प्रयत्नः स्पन्दो न। धात्वर्थमात्रस्य क्रियात्वात्। क्रियाशब्देन धात्वर्थः उच्यते। यजति, जानाति, प्रयतते, संकल्पयति एतेषु स्थलेषु धात्वर्थरूपेण यागज्ञान प्रयत्नादिः भासते किल। एतेषां धात्वर्थत्वात् तेषामपि क्रियात्वमस्ति। अतः कर्तृत्वं नाम क्रियाश्रयत्वं। क्रिया नाम स्पन्दः। स्पन्दः कथम् आत्मनि सर्वगते विभौ भवितुम् अर्हति इति प्रश्नः न कर्तव्यः। स्पन्दः क्रिया इति स्वीक्रियते चेदपि तत्रापि आत्मा प्रयोजकः भवति। प्रयत्नद्वारा स्पन्दः भवति किल। प्रयत्नद्वारा स्पन्दः भवितुम् अर्हति। प्रयत्नेन हि असौ शरीरं स्पन्दे प्रयोजयति। साक्षात् तु न सम्भवति। सर्वगते आत्मनि स्पन्दस्य अभावात् विभुपदार्थे क्रिया न भवति इत्यनेन अभिप्रायेण पुराणेषु उपनिषत्सु च अकर्तृत्ववादाः। तत्र असंगो ह्ययं पुरुषः। असंगो हि अयं पुरुषः। अकर्ता इत्यादि शब्दः पुराणेषु उपनिषत्सु च वर्तते। तत्र अकर्तृत्ववादः कथं सम्भवति इति चेत्
साक्षात् स्पन्दः नास्ति इति अभिप्रायेण अकर्तृत्वम् उक्तम्। क्रियानुकूलः ज्ञानादिः अस्य अस्ति इति कृत्वा सः कर्ता भवति। सः कर्ता भवति। सः कर्ता भवति इति उक्तमस्ति। किं पुनः शरीरव्यतिरिक्त आत्मसद्भावे प्रमाणम्? शरीरातिरिक्त आत्मा वर्तते इत्यत्र किं प्रमाणम् इति चेत् प्राणनादिलिङ्गं सुखादयश्च। शरीरातिरिक्तः आत्मा अस्ति इत्यत्र किं प्रमाणम् इति चेत् प्राणनादिलिङ्गं प्रमाणम्। इदं तु वैशेषिकेण उक्तं। प्राणनं मूर्छनम् इत्यादिकं भवति किल। प्राणनं नाम श्वास उच्छ्वासनं, श्वास उच्छ्वासनादि उच्छ्वसनादिकम् इत्यादिकं भवति। सुखादयश्च प्राणनादि शब्देन कोष्ठ्यस्य वायोः ऊर्ध्व अधोगमनवृत्ति विशेषस्य प्राणनादि शब्दवाच्यस्य हेतुभूतः प्रयत्नः उच्यते। प्राणनादि लिंगम् इत्युक्ते किल। प्राणनं न किं भवति, प्रयत्नः एव। कोष्ठ्यस्य वायोः, कोष्ठ्यम् अत्र यः वायुः अस्ति तस्य ऊर्ध्व अधोगमनम्, ऊर्ध्वगमनम् अधोगमनम् इति वर्तते। इदमेव प्राणनं। तस्य हेतुभूतः यः प्रयत्नः, तेन तस्य प्रयत्नस्य आश्रयतया शरीरातिरिक्तः आत्मा सिद्ध्यति। सः प्रयत्नः शरीरनिष्ठा नास्ति, आत्मनिष्ठा। सच प्राणनादिः सुखादयश्च न शरीरधर्माः सम्भवन्ति। इदं तु प्रसिद्धम्। अयावच्छरीरभावित्वात् शरीरधर्मश्चेद् यावच्छरीरभावी भवेत्। यावच्छरीरभावित्वं नाम किं ज्ञायते वा? शरीरं यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं शरीरगत रूपं रसः गन्धः सर्वमपि भवति। परन्तु प्राणनादिकं यावच्छरीरभावी नास्ति। तदा तदा अन्यः वायुः आगच्छति। तदा तदा अन्यः वायुः आगच्छति, वर्तमानः वायुः बहिर्गच्छति। तथा न भवति चेत् अयं न जीवति इत्यर्थः। तत्र यदा अयं प्रसूतः तस्मिन् समये वर्तमानः वायुरेव इदानीमपि अस्ति इत्युक्तौ अयं जीवति इति नार्थः किल। अयावच्छरीरभावित्वं नाम शरीर सत्ता समकालिक ध्वंस प्रतियोगित्वं। शरीरम् अस्ति चेदेव यस्य ध्वंसा भवति तत् अयावच्छरीरभावी। ये हि कार्यद्रव्यवर्तिनः विशेषगुणाः रूपादयः, पश्यन्तु घटपटादिषु रूपादिकं वर्तते, ते विरोधि गुणान्तराद्वा द्रव्यनाशाद्वा विनश्यन्ति। परमाणुषु अन्यः गुणः जायते चेत् अन्यत् रूपम् आगच्छति चेत् गच्छति, अथवा द्रव्यं नश्यति चेत् रूपं नश्यति। प्राणनादयस्तु तद्भावेपि नश्यन्ति, विरोधि गुणाभावेपि नश्यन्ति। मृतावस्थायाम् इति न शरीरगुणाः। मृतावस्थायां प्राणनादिः नास्ति। मृतावस्थायां प्राणनादिः नास्ति। अस्ति चेत् तत्र कथं मृतः भवति? मृता न शरीरगुणाः। तथा ज्ञानमपि अयावच्छरीरभावित्वादेव न शरीरधर्मः। इदं सर्वं भवद्भिः ज्ञायते। ज्ञानं प्रयत्नः अयावच्छरीरभाविगुणं। तथा ये प्रत्यक्षविषयाः, इदं तु श्वः वदामि वा? श्वः वदामि।